अस्य श्रीबुधकवचस्तोत्रमहामन्त्रस्य कस्य परुषिः अनुष्टुप्छन्दः बुधो देवता बुधप्रीत्यर्थे जपे विनियोगः अध बुधकवचम् बुधस्तु पुस्तकधरः कुङ्कुमस्य समद्युतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिञ्च पातु मे सौम्यः शिरोदेशम्बुधस्तदा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम पातु विदोः पुत्रौ भुजौ पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनीरौहिणेयश्च पातु जङ्घे वुकिलः प्रदः पादौ मे बोधनः पातु पातु सौम्यो वुकिलं वपुः अधः फलश्रुतिः दिव्यं, दिव्यम् सर्वपापप्रणाशनम् सर्वरोगप्रशमनम् सर्वदुःखनिवारणम् आयुरारोग्यसुभदम् पुत्रपौत्र प्रवर्धनम् यः पठेच्छृण्याद्वापि सर्वत्र विजयीद्भवेत् इति श्रीब्रह्मवैवर्तपुराणि बुधकवचम् सम्पूर्णम्